सलापातितातवन्ते सदेवि भूतं दशफलतनुजनं भूतचेतियं नमामि वन्दामि चेतितं शारीरिकदातामहाबोधि बोधरूपं सकलं सदा यासमातिनिसीनावं सभाति विजयम् अकं पादोसंवयतं सदा वन्दे तं बोधिपादपम् इमे एते महाबोधि लोकनाथेन पूजितम् अहं पीते नमस्सामि बोधिराजं नमस्तुते बोधिराजं नमस्तुते बोधिराजं नमस्तुते इति वेसं भगवन् अरहं सम्मा सम्बुद्ध बीजाचरणसम्पन्नं सुगतो लोकविदुम् अनन्तर पुरिसदं वसरति सततीवमनसनं बोध भगवन्ति बोधं जीवितपर्यन्तं शरणं गच्छामि ये च भूतम् अतीतं च ये च भूतम् अनागतं प्रज्वलं च ये भूतम् अहं वन्दामि सम्पदं दाति मे शरणं आज्ञं बोध मे शरणं वरं गीतेन सचवचेन आदति च मङ्गलं बोधमङ्केन वन्देऽहं पदपन्संवरतमं बोधेयो कलितो दोष बोधकमततं मम यं केचिरतनं लोके विजते विविधं पदं रतनं बोधसमानास्ते तस्मात् सोऽति भवन्तु ते स्वाखातो भगवतं धम्मं सन्तिदेकम् अकमदिकायीपासिकम् उपनायिकं पचतं विदितं वीर्यहेते धम्मं जीवितपर्यन्तं शरणं गच्छामि ये च धम्मम् अतीतं ये च धम्मम् अनागतं प्रज्वलं च ये धम्मम् अहं वन्दामि सपदं दाति मे शरणं आज्ञं ददामि शरणं वरं एतेन सचवचेन आदति जयमङ्गलम् ओतमङ्केन वन्देऽहं धम्मं चतुर्विधं वरं दामेयो कलितो दोषो धम्मो कमततं मम यं केचिरतनं लोके विजते विविधं पदं रतनं धम्मसमानास्ते तस्मात् सोऽति भवन्तु ते सुवतिबन्धं भगवतो सवकसङ्घं ओजवतिबन्धं भगवतो सवकसङ्घं न्यायपतिबन्धं भगवतो सवकसङ्घं समीचिपतिबन्धं भगवतो सवकसङ्घं यदिदं चत्वारि पुरीशयकारि पादपुरीशभूकरं ये स भगवतो सवकसङ्घम् आहुनीयं पाहुनीयं दक्षिणीयम् अञ्जलिकरणीयम् अनातरं पुण्यं खेतं लोकं सति सङ्गं जीवितपर्यन्तं शरणं गच्छामि ये च सङ्गम् अतीतं च ये च सङ्गम् अनागतं प्रज्वलं च ये सङ्गम् अहं वन्दामि सपदं दाति मे शरणं आज्ञम्